इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायंकाले स्वस्य पञ्चराष्ट्राणां यात्रायाः प्रथमचरणे घानादेशं प्राप्स्यति। घाना संसदः संयुक्त सम्मेलनं च सम्बोधयिष्यति। क्वाड सदस्याः पहलगाम आतंक आक्रमणस्य निन्दां कुर्वन्तः अपराधं विरुध्य अविलम्बेन कार्याचरणाय प्रस्तावं प्रस्तुतवन्तः। भारतीय वैद्यकीय संशोधन परिषद, भारतीय चिकित्सानुसंधान परिषदोश्च अध्ययनेन कोविड-19 व्याक्सीन इत्यनेन सह आकस्मिक मृत्योः प्रकरणानां न कोऽपि सम्बन्धः अस्ति इति सिद्धम्। अद्य प्रातःकाले जम्मूराज्यात् श्री अमरनाथ तीर्थयात्रायै श्रद्धालूनां प्रथमो समूहः कश्मीरराज्यं प्रति प्रस्थितः। अपि च ऋतुविज्ञान विभागेन उत्तरमध्यभारते वर्षायै नारंगवर्णीय सूचना दत्तास्ति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी घाना, ट्रिनिडाड, टोबैको, अर्जेंटीना, ब्राजील, नामीबिया इत्येतेषां पञ्चदेशानां यात्रारम्भं विहितवान्। प्रथमचरणे श्रीमोदी अद्य सायंकाले घानादेशं प्राप्स्यति। प्रवासकाले प्रधानमन्त्री घानादेशस्य संसदम् अपि सम्बोधयिष्यति। स्वस्य प्रस्थानवक्तव्ये प्रधानमन्त्री मोदी उक्तवान् यत् घानादेशः वैश्विक दक्षिणक्षेत्रे बहुमूल्यः सहभागी अस्ति। अफ्रीका संघे पश्चिम अफ्रीका राष्ट्राणाम् आर्थिक समुदाये च महत्वपूर्णां भूमिकां देशोऽयं निर्वहतीति। अद्य सायंकाले प्रधानमन्त्री मोदी अक्रा नगरे आगमिष्यति, यत्र तस्मै औपचारिकं स्वागतं सम्मानं च प्रदास्यते। घानादेशस्य राष्ट्रपतिः जॉन महामा इत्यस्य कार्यकालारम्भे एव यात्रेयं जायते। मन्यते यत् उभौ नेतारौ द्वैपाक्षिक सम्बन्धान् दृढीकृत्य निरन्तरतां प्रति च अवधानं करिष्यन्तीति। भारतस्य साहाय्येन निर्मिते राष्ट्रपति भवने उच्चस्तरीय वार्ता भविष्यति। प्रमुखासु चर्चासु आर्थिक सहयोगः, कृषिः, रक्षणं, डिजिटल आधारित संरचना, पश्चिम अफ्रीका देशस्य कृते क्षेत्रीय वैक्सीन केन्द्रस्य स्थापना च अन्तर्निहिताः बिन्दवः भविष्यन्ति। संयुक्तायोगस्य नवीकरणं, सांस्कृतिक विनिमय कार्यक्रमाः, आयुर्वेदे च सहयोगः इत्यादयः अनेकाः सन्धयः अपेक्षिताः सन्ति। आकाशवाणी वार्तायाः विशेष संवादे घानादेशे भारतस्य उच्चायुक्तः मनीष गुप्तः पश्चिम अफ्रीका देशस्य आर्थिक पुनः निर्धारण कार्यसूच्यां भारतस्य महत्वपूर्णां भूमिकां निरन्तरं निर्वहतीति उक्तवान्। Ghana's economy is now on the rebound. Once the country gets out of the economic restructuring, you will have a slew of foreign investments, and that offers a new opportunities also to the Indian companies to invest over here. And especially in the context of the Ghana's economic reset agenda, which offers ample opportunities in the fields of agriculture, healthcare, manufacturing sector, and also the IT sector. तदनन्तरं मोदीवर्यः श्वः ट्रिनिडाड टोबैको देशयोः द्विदिवसीय यात्रायै प्रस्थानं करिष्यति। क्वाड सदस्याः पहलगाम आतंकाक्रमणस्य अपराधिभ्यः, आयोजकेभ्यः, वित्तपोषकेभ्यश्च अविलम्बेन न्यायपरिधौ आनयनस्य आवाहनं कृतवन्तः। संयुक्तराष्ट्रस्य सदस्यदेशेभ्यः एतदर्थं सहयोगाभिवर्धनाय आग्रहः अपि तैः विहितः। वाशिंगटन डीसी इत्यत्र आयोजिते क्वाड विदेश मन्त्रिमण्डलस्य संयुक्त वक्तव्ये जम्मू कश्मीरस्य पहलगाम आततायिनः आक्रमणस्य कठोरतमरूपेण निन्दा कृता। अद्य प्रातःकाले जम्मूराज्यात् श्री अमरनाथ तीर्थयात्रायै श्रद्धालूनां प्रथमो समूहः कश्मीरराज्यं प्रति प्रस्थितः। उपराज्यपालेन मनोज सिन्हा वर्येण भगवती नगर स्थिताधार शिविरात् उक्तः समूहः औपचारिकतया प्रेषितः। पवित्रेयं गुहा हिन्दुधर्मावलम्बिनां प्रमुख तीर्थस्थानं वर्तते, यत्र शिवलिंग सदृशस्य हिमस्तम्भस्य प्रसिद्धिः विश्वविदितमस्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति।
केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्री अवदत् यत् भारतीय चिकित्सानुसंधान परिषद अखिल भारतीय आयुर्विज्ञान संस्थानयोः विस्तृताध्ययनेन कोविड-19 मसूरणया साकं कोविड-19 जायमानानां वयस्कानाम् आकस्मिक मृत्यूनां मध्ये न कोऽपि सम्बन्धः अस्तीति। ICMR अथ NCDC इति च मिलित्वा विशेषतः 18तः 45 वर्षाणां युववर्गस्य आकस्मिकानाम् अव्यक्तानां च मृत्यूनां कारणानां विवेचनार्थं कार्यं कृतवन्तौ। श्रम वृत्तिमन्त्री मनसुख माण्डवीयः अद्य अवदत् यत् अग्रिमेषु 4 वर्षेषु कर्मचारिभ्यः तेषां नियोक्तृभ्यश्च 1 लाख कोटि रूप्यकाणि वृत्तिसम्बद्ध प्रोत्साहन योजना माध्यमेन दास्यन्ते। नवदेहल्यां प्रसारमाध्यमैः सह वार्तालापं कुर्वन् मन्त्री उक्तवान् यत् एषा योजना सर्वकारस्य वृत्तिकेन्द्रिक नीतेः परिणामः अस्तीति। ये स्कीम प्रधानमंत्री जी की एम्प्लॉयमेंट सेंट्रिक नीति का नतीजा है। देश के युवाओं को रोजगार मिले, उसके लिए 5 साल का कार्यक्रम मोदी जी ने बनाया था। उसके तहत ELI स्कीम लाई गई है। ELI स्कीम के द्वारा देश में जो यूथ नया जॉब में आता है उसको 1 साल में 2 किस्त में 7,500 रुपया DBT के माध्यम से उसके अकाउंट में डाला जाएगा। अद्य 6G इंडस्ट्रीज लिमिटेड इत्युद्योगेन सोमवासरे तेलंगाना राज्यस्य संगारेड्डी मण्डले तस्य एकके दुरापादितायां दुर्घटनायां मृतकाणां परिवारेभ्यः 1 कोटि रूप्यकाणां अनुग्रहधनस्य घोषणा कृता। एकस्मिन् वक्तव्ये उद्योगेन उक्तं यत् दुर्घटनायां 40 कर्मचारिणां क्षतिः अभवत्, अन्ये च 33 जनाः व्रणिताः अभवन्निति। केरलस्य निलम्बूर विधानसभा उपनिर्वाचने जमात ए इस्लामी इत्यस्य समर्थनेन कांग्रेस दल प्रत्याशी विजयी अभवत् इति भाजपेति दलेन आरोपितमस्ति। नवदेहल्यां प्रसारमाध्यमान् सम्बोधयन् केरल भाजपेति दलस्य राज्याध्यक्षः राजीव चन्द्रशेखरः कांग्रेस दलं तुष्टीकरणस्य राजनीतिं करोतीति आरोपितवान्। सः उक्तवान् यत् 18-2000 वर्षे कांग्रेस दलस्य पूर्व मुख्यमन्त्री उम्मन चाण्डी इत्येषोऽपि न्यायालये उक्तवान् आसीत् यत् जमात ए इस्लामी एका अपायकरी राष्ट्रद्रोहिणी च संस्था अस्तीति। भारतस्य केन्द्रीय संस्कृति मन्त्री गजेन्द्र सिंह शेखावतः अद्य नवदिल्ल्यां DDA शालीमारबाग क्षेत्रे स्थितस्य शीश महल इत्यस्य अन्येषां च पुरातत्त्वीय रचनानाम् उद्घाटनम् अकरोत्। अवसरेऽस्मिन् सभां सम्बोधयन् श्री गजेन्द्र सिंह शेखावतः उद्यानस्य जीर्णोद्धारकार्याय भारतीय पुरातत्व सर्वेक्षण संस्थायाः दिल्ली विकास प्राधिकरणस्य च प्रशंसां कृतवान्। भारत ऋतुविज्ञान विभागेन हिमाचल प्रदेश, उत्तराखण्ड, उत्तरप्रदेश, मध्यप्रदेश, गुजरात, राजस्थान, महाराष्ट्रादीनां च कैश्चित् भागैः सह उत्तर मध्य भारतयोश्च उत्कट वर्षायाः संभावनाम् अभिलक्ष्य नारंगी संचेतना दत्तास्ति। अद्य कोंकण गोवा राज्ये मध्यप्रदेश महाराष्ट्रे च पृथक् पृथक् स्थानेषु अपि प्रबलात् अति प्रबलतमा वर्षा भविष्यतीति संभाव्यते। पूर्वभारते अद्य अरुणाचल प्रदेशे ओडिशा राज्ये च तथैव ऋतोः स्थितिः अनुवर्तते। मुम्बई नगराय च विभागेन पीत संचेतना प्रदत्तास्ति। हिमाचल प्रदेशेऽपि मेघस्फोटादिभिः सह वर्षाधिक्यत्वात् भूस्खलनस्यापि संभावना प्रकटितास्ति। अन्ते क्रीडावार्तायां क्रिकेट क्रीडायां कश्चित् कालपूर्वं बर्मिंघम नगरस्य एजबास्टन नगरे एंडरसन तेंडुलकर ट्रॉफीति श्रृंखलायाः द्वितीयायां निकषस्पर्धायां प्रथमदिवसे इंग्लैंड देशं विरुध्य भारतं 2 क्रीडकयोः हानौ भोजनावकाशं यावत् 98 धावनाङ्कान् समर्जयत्। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायंकाले स्वस्य 5 राष्ट्राणां यात्रायाः प्रथमचरणे घानादेशं प्राप्स्यति। क्वाड सदस्याः पहलगाम आतंक आक्रमणस्य निन्दां कुर्वन्तः अपराधं विरुध्य अविलम्बेन कार्याचरणाय प्रस्तावं प्रस्तुतवन्तः। भारतीय वैद्यकीय संशोधन परिषद, भारतीय चिकित्सानुसंधान परिषदोश्च अध्ययनेन कोविड-19 वैक्सीन इत्यनेन सह आकस्मिक मृत्योः प्रकरणानां न कोऽपि सम्बन्धः अस्तीति सिद्धम्। अद्य प्रातः काले जम्मूराज्यात् श्री अमरनाथ तीर्थयात्रायै श्रद्धालूनां प्रथमो समूहः कश्मीरराज्यं प्रति प्रस्थितः इति वार्ताः।